ॐ श्री गणेशाय नमः। शनि कवच। अस्य श्री शनैश्चर कवच स्तोत्र मन्त्रस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, श्रीं शक्तिः, सूं कीलकं, शनैश्चर प्रीत्यर्थं जपे विनियोगः। नीलांबरो नीलवपुः किरीटी ग्रधस्थितस्त्रास्करो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम सस्याद्वरदः शान्तदः। शृणुध्वजमृखयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावाजं वज्रपञ्चरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठ भुजो पातु महाभुजः। स्कन्धो पातु शनिश्चैव करो पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पातवस्स्थिता। नाभिं ग्रहपतिं पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पदो मन्दगति पातु सर्वाङ्गं पातु पिप्पलः। अङ्गो पापानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायतो पीडा प्रीतो भवन्ति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानागतोऽपि वा कलात्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यवे जन्म द्वितीयगे कवचं पठेत् नित्यं न पीडा जायते क्वचित्। इत्येत कवचं दिव्यं शौर्येर्ये निर्मितः पुरा। जन्मलग्नस्थितास्दोषान् सर्वान् नाश्यते प्रभुः।